शास्त्रस्य कुत्रपर्यन्तम् अधीतं किमपि नाम कस्मिंश्चित् छन्दसि यदि सन्देहः अस्ति चेत् एकं वारं सूचयन्तु पृच्छन्तु महोदय तदा भुजंग तस्मिन् प्रयातम सन्दर्भे एकवारं वदतु। भुजंग प्रयातम। भुजङ्गप्रयातं आम् महोदय। भुजङ्गप्रयातं भुजङ्गप्रयातस्य किम् उदाहरणं वा लक्षणं? छन्दः इति छन्दः उदाहरणं। भुजङ्गप्रयातं भुजङ्गप्रयातं भवेद्यैश्चतुर्भिः यगन् चतुर्भिः चत्वारि भवति चेत् तदा यगणाः चत्वारः यगणाः यत्र भवन्ति तत् नाम तद्वृत्तं भुजङ्गप्रयातं भवति। भुजङ्गप्रयातं भवेद्यैश्चतुर्भिः। अत्र सम्यक्तया न तातो न माता न बन्धुर्न दाता इत्यादिकं सर्वम् अधीतमेव अस्माभिः। इतोपि अत्र नाम अस्मिन् छन्दस्य एव इदमपि अन्तर्भवति। रुद्राष्टकस्य सर्वाणि अपि पद्यानि नमामि शमीशाननिर्वाणरूपं विभुं व्यापकं ब्रह्मवेदस्वरूपं निजं निर्गुणं निर्विकल्पं निरीहं चिदाकाशमाकाशवासं भजेऽहम्। एवं सर्वाणि छन्दानि नाम सर्वाणि पद्यानि एवं गातुं शक्नुवन्ति। अन्येन स्वरेण अपि गातुं शक्नुवन्ति। पुनः स्रग्विणी अत्र रगणचतुष्टयं चत्वारः रगणाः भवन्ति। रगणः नाम SIS गुरुः लघुः गुरुः यत्र भवति चेत् रगणः स्रग्विणी इतः परम् अस्ति खलु स्रग्विणी अस्ति। पुनः रगणः स्रग्विणी रगणः चत्वारः रगणाः भवन्ति। पुनश्च प्रहर्षिणी म्नौ द्रौगः त्रिदशयतिः प्रहर्षिणीयम्। पुनः वसन्ततिलका उक्ता वसन्ततिलका तभजा जगौगः। पुनः मालिनी छन्दः ननमययुतेयं मालिनी भोगिलोकैः। अत्रैव वयं स्मः आस्म अत्रैव वयम् आस्म नाम विरामः अत्रैव कृतं। परञ्च एकं वारम् इतोपि सूचयामि चेत् मगणः मालिनी छन्दः ननमययुतेयं मालिनी भोगिलोकैः ननमययुतेयं मालिनी भोगिलोकैः। छन्दोलक्षणम् एवं वर्तते। नाम नगण नगण मगण मगणः यगणैः सहिता मालिनी नामकं वृत्तं भवति। अत्र भोगिभिः नागैः अष्टभिः तथा च लोकैः भूरादिभिः सप्तभिः यतिः प्रत्येकं चरणे 13 वर्णाः अत्र भवन्ति। नाम अस्मिन् छन्दसि 13 वर्णाः भवन्ति। यथा PPT मध्ये पश्यन्तु नगणः नगणः मगणः यगणः यगणः उदाहरणे एव नाम लक्षणे एव कथं अस्य छन्दसः लक्षणं कथं घटते। ननमययुतेयं मालिनी भोगिलोकैः यतिः अपि नाम प्रथमं अष्टभिः नाम अष्टवर्णाः यावत्पर्यन्तं भवन्ति तावत्पर्यन्तं प्रथमः विश्रामः प्रथमा यतिः। अनन्तरं सप्तवर्णेषु मालिनी भोगिलोकैः इति सप्तवर्णेषु यतिः अत्र भविष्यति। अस्य छन्दसः उदाहरणानि पश्यन्तु।
दृष्टमेव तथा च तत् ह्यः अस्माभिः गीतमपि अथ नयन समुत्थम ज्योतिरत्रेरिवद्यौः सरस सरसरिदिव तेजो वह्निनिश्च्यूतमैशम् नरपतिकुलभूत्यै गर्भमाधत्तराज्ञी गुरुभिरभिनिविष्टं लोकपालानुभावैः। एवं प्रकारेण अस्य छन्दसः उदाहरणानि भवन्तः गातुं शक्नुवन्ति। तथा च अभिज्ञानशाकुन्तलस्य प्रसिद्धम् एकं पद्यं वर्तते, न खलु बाणः सन्निपात्यो यमस्मिन् मृदुनि मृगशरीरे पुष्पराशा विवाग्निः वबत हरिणकानां जीवितं चातिलोलम् क्वच निशितनिपाताः वज्रसाराः सरस्ते शरास्ते वज्रसाराः सरास्ते। विसर्गः अस्ति, अतएव सकारेण संयुक्तः विसर्गः भवति। तस्य उच्चारणं स्पष्टतया अस्माभिः श्रोतुं न शक्यते, परञ्च उच्चारणं भवति। तथैव अतुलितबलधामं भवद्भिः सर्वैरपि मालिनी छन्दसः प्रायः उदाहरणानि श्रावितानि चेत् अत्र पुनः समययापनम् अस्माभिः न क्रियते, पुनः अग्रे चलामः। कुत्रापि सन्देहः अस्ति वा मालिनी छन्दसि लक्षणे तथा च इतोपि उदाहरणे गणव्यवस्थायां न मय य नगणः नगणः मगणः यगणः यगणः, तस्य गणव्यवस्थायां केवलं तदेव नाम केवलं स एव विकल्पः यत् अभ्यासः। तत्र कारणं केवलम् अभ्यासः एव। यदा अभ्यासं करिष्यन्ति तदा एव सम्यक्तया तत्र निपुणतां प्राप्स्यन्ति, मस्तिष्के सर्वं समागमिष्यति। नाम भगणः चेत् आदिगुरुः, जगणः मध्यगुरुः, मगणः वदन्तु। गुरुः गुरुत्रयम् मस्त्रिगुरुः नाम गुरुत्रयम्, तदेव गुरुत्रयं मस्त्रिगुरुः। गुरुत्रयं लघुत्रयं किं भवति? नगणः नगणः आदिलघुः भागणः आदिगुरुः भगणः भवति। आदिलघुः अत्रैव अधीतं खलु, पश्यन् अत्र यगणः अस्ति, यगणः भवति आदि यगणः आदिलघुः यगणः। आदिलघुः यगणः। अस्तु, अत्र सन्देहः नास्ति चेत् इदानीं कुत्र नाम पञ्चचामरम् आदि इत्युक्ते सन्देहः। हरि ओम्। आदि इत्युक्ते प्रथमे एव न किं महोदय? आदि इत्युक्ते प्रथमाक्षरः, प्रथमः गणः, प्रथमाक्षरः, प्रथमः वर्णः। नाम यथा अत्र मालिनी छन्दसि प्रथमः वर्णः नकारः। नाम चेत् आदि अत्र तु सर्वे लघवः एव। यथा अत्र पश्यन्तु, आदि लघुः यगणः चेत् प्रथमः वर्णः लघुः भविष्यति। प्रथमः वर्णः ह्रस्वः यत्र भवति चेत् यगणः चेत् आदिलघुः यगणः। गुरुत्रयं मगणः, लघुत्रयं नगणः। चिन्ता नास्ति, सर्वं। रगणः कुत्र भवति? रलमध्यः किं स्मरन्ति? अस्तु, पश्यन्तु, एकं वारम् अवलोकयन्तु। इदानीं प्रसिद्धम् एकम् इतोपि वृत्तं छन्दः वर्तते, प्रायः सर्वैः श्रुतं स्यात् चेत् इदं छन्दः वर्तते पञ्चचामरम्। श्रुतं वा पञ्चचामरं? चेत्
अस्मिन् सन्दर्भे किञ्चित् चर्चां कुर्मः। अस्य लक्षणं वर्तते, पञ्चचामरस्य लक्षणम् अस्ति जरौ जगौ जरौ जरौ जगाविदं वदन्ति पञ्चचामरम्। जरौ जरौ जगाविदं वदन्ति पञ्चचामरम्। उदाहरणं किमस्ति स्मरन्ति वा? पञ्चचामरस्य उदाहरणं किमस्ति? अस्तु, लक्षण विषय लक्षण संदर्भे प्रथमं पठामः। जरौ जरौ जगौ अर्थात जगणः रगणः जगणः रगणः जगणैः तथा च गुरुयुक्तं पंचचामरं नामकं वृत्तं छन्दः वा भवति। अत्र पंचचामरं वृत्तं भवति पादान्ते यतिः। अत्र अस्मिन् छन्दसि षोडश वर्णाः भवन्ति। षोडश वर्णाः अक्षराः भवन्ति अस्मिन् छन्दसि चेत् अस्य उदाहरणे एव कथं घटते अत्र अवलोकयितुं शक्नुवन्ति। जरौ जरौ जगाविदं वदन्ति पञ्चचामरम्। अन्तिमे एव यतिः वर्तते। जरौ जरौ जगाविदं वदन्ति पञ्चचामरम्, अन्तिमे यतिः भविष्यति चेत् जगणः रगणः जगणः नाम जगणः रगणः जगणः रगणः जगणः पुनः गुरु चेत् अत्र कथं घटितम् एकं वारम् अत्र दृष्टमेव। उदाहरणम् अस्य किमस्ति? जटाटवी गलज्जल प्रवाह पावितस्थले गले वलम्ब्य लम्बिताम्बुजंग तुंगमालिकाम् डमड्डमड्डमड्डमन्निनादवड्डमर्वयम् चकार चण्ड ताण्डवं तनोतु नः शिवः शिवम्। पश्यन्तु अत्र अस्मिन् पद्ये कथं अस्य लक्षणं घटितम् अवलोकयितुं शक्नुवन्ति सम्यक्तया। उदाहरणे एवमेव अन्यानि अपि उदाहरणानि सन्ति। यथा मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। गणेश पंचरत्नं नामकम् एकं स्तोत्रं वर्तते। तत्रापि पंचचामरं वृत्तं छन्दः वर्तते चेत् एवम् अत्र अवलोकयितुं शक्नुवन्ति। अत्र पश्यन्तु एकं वारं जटाट जगणः वीगल वीगल रगणः मध्ये लघु रगणः अस्ति वा? कुत्रापि सन्देहः संशीतिः अस्ति? जलप् जगणः जलप् पुनः वाहपा। वस्तुतः सर्वे नाम सर्वेपि शब्दाः सहैव भविष्यन्ति, परञ्च अहं नाम अवबोधयितुं अत्र पृथक् कृतवान् अस्मि। एकं वारम् अत्र यदा पद्यं पश्यन्ति भवन्तः चेत् प्रायः संयुक्तरूपेण अत्र मिलति चेत् वीगल जलप् जलप्र वाहपा वितस्थ ले गलेव लम्ब्य लम्ब्यल पुनः बीताम्भू जगणः पुनः जंगतु रगणः पुनः गमाली जगणः काम गुरुः चेत् एवं अत्रापि डमड्डमड्डमड्डमन्। यदि एकोऽपि वर्णः इतस्ततः भवति चेत् गण व्यवस्था सम्यक् न भविष्यति। एकोऽपि अक्षरः एकापि मात्रा पश्यन्तु। यदि अत्र वयम् अस्मिन् अक्षरे नाम अस्मिन् वर्णे नाम यदि अत्र पश्यन्तु द
दकारं यदि वयं दीर्घं कुर्मः चेत् सर्वापि गणव्यवस्था नश्यति, नाम छन्दोभङ्गः भवति, पुनश्च छन्दलक्षणं वर्तते यद् तदपि न घटयिष्यति, न घटते। घटते वा? अत्र रगणः न भविष्यति यदि दीर्घं कुर्मः चेत् चेत् नाम यदि पद्यं लिखन्ति चेत् मात्रा वर्णं ह्रस्व गुरुः एवं विचार्य एव लेखनीयं, नो चेत् गणव्यवस्थायां बहु कष्टं भविष्यति, सर्वमपि इतस्ततः भविष्यति, शुद्धं न भविष्यति, है ना। यदि शिवाः कुर्मः, शिवाः शिवं तत्र नश्यति, तनोतु अस्ति, तानोतु यदि करोति चेत् तत्र चकार अस्ति, चाकार यदि क्रियते, चाकार चा यदि क्रियते चेत् तत्र सर्वम् इतस्ततः गच्छति, है ना। अतएव सर्वम् अवलोक्य नाम गुरु लघु बहु विचार्य एव तत्र वर्णाः संस्थापनीयाः, नाम ये लिखितवन्तः छन्दशास्त्रं नाम कियत् सुन्दरं विचार्य लिखितवन्तः ते। अतएव सम्यक्तया अत्र अभ्यासः करिष्यन्ति यदा तदा एव साफल्यं फलं वा प्राप्स्यन्ति इति निश्चितम् एव खलु, चिन्ता नास्ति। पुनः पञ्चचामरस्य उदाहरणम्, इतोपि उदाहरणानि अभ्यासार्थं तु किम् अत्रैव पञ्चचामरस्य एव नाम शिवताण्डवस्तोत्रस्य एव इतोपि पद्यानि सन्ति, अन्यानि अपि यदि पश्यन्ति ग्रन्थम् अवलोकयन्ति नाम उदाहरण स्तोत्रसाहित्येपि इतोपि पञ्चचामरस्य छन्दांसि वर्तन्ते, यथा अत्रैव दर्शितमेव गणेशपञ्चरत्नम्, इतोपि अन्यानि अपि उदाहरणानि सन्ति। अत्र पुनः अग्रे अस्ति शिखरिणी छन्दः, पश्यामः, अग्रे चलामः। महोदय एकवारं पञ्चचामरं छन्द उदाहरणम् अभ्यासं कुर्मः न किम्? कोऽपि कः गायति? अहमेव वक्तुमिच्छामि महोदय। गायतु गायतु। भवती वा भवान् पश्यतु। भवान् पञ्चचामरम् एकं वारं श्रावयतु। किं श्रावयति? मुदा करोतु वा जटा? अत्र तु जटा कटाः लिखितमस्ति, नाम द्वितीयं पद्यं प्रायः अस्ति। द्वितीयं पद्यं भवान् श्रावयतु। किं यो वदामि? लक्षणं वदामि। लक्षणं वदतु, अनन्तरम् उदाहरणं वदतु। आम् महोदय। जरौ जरौ जगविदं वदन्ति पञ्चचामरम्, जटाकटाः सम्भ्रम भ्रमन्निलिम्प निर्झरि, विलोलवीचिवल्लरि विराजमानमूर्धनि, धगद्धगद्धगज्जल ललाटपट्टपावके, किशोरचन्द्रशेखरे रति प्रतिक्षणं मम, रति प्रतिक्षणं मम। अवद् वा महोदय? सम्यक् अस्ति। इतोपि यदि अभ्यासः क्रियते चेत् इतोपि भविष्यति। मुदा करात्तमोदकं का गायति? किं भगवान् सवाले महोदय गायति वा? अहं जटाकटा इयं गायति। गायतु गायतु, भवान् गायतु एकं वारम्। जटाकटाः सम्भ्रमन् भ्रमन्निलिप्य निर्झरि, विलोलवीचिवल्लरि विराजमान मूर्धनि, धगद्धगद्धगज्ज्वल ललाटपट्टपावके, किशोरचन्द्रशेखरे रतिः प्रतीक्षणं मम। समीचीनम्। धन्यवाद सञ्चयिता श्रावयतु, एकं पद्यं श्रावयतु।
सस्वरम्। महोदय पङ्क्ति तु सम्यक्तया न जानामि, प्रथमपङ्क्ति वदिष्यामि वा? वदतु वदतु। जटाटवी किमासीत् विस्मृतवती अहम्। जटाटवी गलज्जल। आम्, जटाटवी गलज्जलल्ललाटपट्टपावके किशोरचन्द्रशेखरे रतिः प्रतीक्षणं मम। सम्भवतः अशुद्धमासीत् महोदय। नाम प्रथमं पद्य प्रथमे पद्ये द्वितीयं पद्यं योजितवती। अस्तु, चिन्ता नास्ति। एतानि सर्वाणि स्तोत्राणि महत्त्वपूर्णानि अस्माकं कृते, नाम कण्ठे भवेयुः। वस्तुतः मम पुत्रः अस्ति, न 6 वर्षीयः अस्ति, इदं स्तोत्रं सम्यक् गायति सम्पूर्णं। श्वः श्रावयिष्यति। अस्तु, श्रावयामः। पुनः अत्र इतोपि कोऽपि गायति वा? मुदाकरात्तमोदकं श्रुतं वा? इदं पद्यं कदापि स्तोत्रं श्रुतं न वा? अस्तु, पञ्चचामरम् इदानीम् अधीतम्। आगच्छतु। वदामि महोदय। मुदाकरात् इति किम् अस्ति तत्? मुदाकरात्। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलादरावतं सकं विलासिलोकरक्षकम्। किमस्ति महोदय ततः परम्? अनायकैक नाम यदि पद्यस्य अभ्यासः भविष्यति तदा एव गातुं प्रभवन्ति खलु। अनायकैकनायकं विनाशिते भदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकं मुदाकरात्तमोदकं सदा विमुक्तिसाधकम्। अत्र पञ्चरत्नस्तोत्रमस्ति। अत्र 5 श्लोकाः सन्ति, सर्वेपि एवमेव। अत्रैव नाम इदमेव छन्दः वर्तते। अत्र जटाकटाः, अत्रापि अत्र सर्वाणि अपि पद्यानि सन्ति, नाम कति सन्ति? 15 सन्ति, परञ्च 14 पद्येषु पञ्चचामरः वर्तते। अन्तिमे पद्ये किमस्ति? वसन्ततिलका अस्ति। नाम किं पद्यमस्ति? अन्तिमं पद्यं किमस्ति? पूजावसान समये दशवक्त्रगीतम्। अत्र पञ्चचामरं वसन्ततिलका वर्तते। वसन्ततिलकायाः लक्षणं भवद्भिः अधीतमेव। 14 पद्येषु पञ्चचामरः एव, पञ्चचामरं छन्दः एव। चेत् अभ्यासं कुर्वन्तु, तदा एव नैपुण्यं प्राप्स्यन्ति। महोदय, वद। हरि ओम्। वदतु वदतु। अन्तिमे यत् अस्ति पूजावसान समये दशवक्त्रगीतं यः शम्भुपूजन परं पठते प्रदोषे तत् कथं भवति महोदय? नाम कथं भवति इत्युक्ते भावार्थं पृच्छति वा? किम् उक्तवान् महोदय? किं पृच्छति? अहं नावगतः। अस्तु, अहं वदामि पुनः। तत्र शिवताण्डव स्तोत्रे पूजावसान समये अन्तिमे यत् अस्ति यत् 15 श्लोकम्, पूजावसान समये दशवक्त्रगीतं यः शम्भुपूजन परं पठति प्रदोषे तस्य स्थिरां रथगजेन्द्र तुरङ्गयुक्तां लक्ष्मीं सदैव सुमुखीं प्रददाति शम्भुः। एतत् श्लोकं कथं भवति? वाक्यं सम्यक् अस्ति। कथं भवति श्लोकम् इत्युक्ते? कथं भवति इत्युक्ते फलविषये वा कस्मिन् सन्दर्भे भवान् प्रश्नं पृच्छति? छन्दः उच्चारणं कथं पाठ्यम्? न वसन्ततिलका छन्दः अधीतं खलु। वसन्ततिलका तत्र छन्दः वर्तते चेत् वसन्ततिलकायाः लक्षणं किमस्ति? उक्ता वसन्ततिलका तभजा जगहुगः।
पूजावसान समये दशवक्त्र गीतम् यः शम्भुभोजनमिदं पठति प्रदोषे। कथमपि गातुं शक्नुवन्ति, तत्र गायकस्य किं विद्वत्ता वर्तते कथमपि गाये नाम गानसन्दर्भे भवान् पृच्छति खलु। आचार्य अस्तु आचार्य आम् आम् आचार्य अहं मुदा करत् किञ्चित् अहं गातुम् इच्छामि। गायतु गायतु। स्क्रीन्शाट् स्वीकृतवान् वा? श्लोकः नैव। अस्ति वा भवतां पार्श्वे? आमां स्वीकृतम्। गायतु। किञ्चित् दर्शयतु। अच्छा अच्छा मुदा करत् मोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासी लोकरक्षकम् अनैकैकनायकं विनाशिते भूदैत्यकं नताशुमाशु नाशकं नमामि तं विनायकम्। समीचीनं, सम्यक् अस्ति। पादान्ते नाम पादस्य चरणस्य अन्तिमे यतिः कुर्वन्तु चेत् इतोपि सम्यक्, छन्दोभङ्गः न भवेत्। मुदाकरात् मोदकं सदा विमुक्तिसाधकं, न क्रमशः एव अन्तिमे यतिः भवेत्। जटाकटाः सम्भ्रम भ्रमन्निलिम्प निर्झरी दृशद्विचित्रतल्पयोर्भुजङ्गमौक्तिकस्रजोर् गरिष्ठरत्नलोष्टयो सुहृद्विपक्षपक्षयोः। एवं अपरं पद्यमस्ति, अत्र अहं योजितवान्। तथा इमं हि नित्यमेव मुक्तमुत्तमोत्तमं स्तवम् पठन् स्मरन् ब्रुवन्नरो विशुद्धिमेति सन्ततम् हरे गुरौ सुभक्तिमाशु याति नान्यथा गतिम् विमोहनं हि देहिनां सुशङ्करस्य चिन्तनम्। एवं अस्तु चेत् अग्रे गच्छामः वा, नो चेत् अत्रैव समयः गच्छति। केवलं अद्य अस्ति, पुनः श्वः पाठः, पुनः श्वः षोडश दिनाङ्कः, सप्तदशे केवलं समापनं भविष्यति। अतएव इदानीं शीघ्रं इतोपि 4 वा 5, इदानीं 15 तु वयं स्मः एव, इतोपि 5 वा 6 छन्दांसि सन्ति चेत् शीघ्रं अद्य प्रायः अधिकाधिकं पठामः, श्वः केवलं 3 वा 4 प्रायः संस्थापयामः। एतावता एव महोदय छन्दाः। एतावता एव छन्दाः। न सन्ति तु बहूनि छन्दांसि सन्ति खलु। तत्र यदि बृहत् पुनः कक्षां कुर्मः चेत् इतोपि पाठयामः। वस्तुतः एतानि सामान्य छन्दांसि सन्ति, नाम बहु प्रचलितानि छन्दांसि एतानि सन्ति। अतएव केवलम् एतानि एव अध्यापयितुं स्वीकृतानि। इतोपि अग्रे यदा छन्दशास्त्रस्य बहु विस्तृतत्वं वर्तते, नाम बाहुल्यम् अस्ति। इदं पुस्तकं वृत्तरत्नाकरः ग्रन्थः अस्ति, रत्नाकरः अस्ति, वृत्तस्य रत्नाकरः, वृत्तस्य रत्नाकरः समुद्रः, रत्नाकरः इत्युक्ते समुद्रः। अत्र प्रायः 6 अध्यायाः सन्ति। कति सन्ति? 5 वा 6 अध्यायाः सन्ति। हरि ओम् महोदय, इदं PDF अस्माभिः प्राप्यन्ते वा? PDF? आमां प्राप्यन्ते वा? PDF अहं क्रमशः यदि इतोपि सम्यक् कृत्वा सर्वे, इदानीम् इतोपि शुद्धं नास्ति, कुत्रापि उदाहरणं नास्ति। उदाहरणं सर्वं विलिख्य PDF नाम 5 दिवसाभ्यन्तरे एव प्रेषयिष्यामि, है न? साधु साधु। 5 दिवसाभ्यन्तरे एव प्रेषयिष्यामि, है न? अस्तु। अस्तु चेत् पुनः शिखरिणी छन्द सन्दर्भे
इदानीं पञ्चचामरम् इदानीं पर्यन्तम् अधीतं गीतमपि तस्य रागः अपि भवद्भिः ज्ञातः। इदानीं वयं पठामः, प्रविशामः शिखरिणी छन्दसि। शिखरिणी छन्दसन्दर्भे किञ्चित् पठामः। अस्य लक्षणं वर्तते शिखरिणी छन्दसः रसैरुद्रैश्छिन्ना यमनसभलागः शिखरिणी। रसैरुद्रैश्छिन्ना यमनसभलागः शिखरिणी। यगण मगण नगण सगण भगणैः लघुगुरुभ्यां च शिखरिणी वृत्तं भवति। रसैः अर्थात् षड्भिः, रुद्रैः एकादशभिः, छिन्ना इत्युक्ते यतिः भवति। अस्मिन् छन्दसि नाम षड्भिः वर्णैः तथा च एकादशभिः वर्णैः यतिः भवति। रसैरुद्रैश्छिन्ना यमनसभलागः शिखरिणी। अत्र पश्यन्तु, अत्रैव नाम लक्षणे एव कथं लक्षणं घटते, लक्षणे एव लक्षणं घटते खलु। रसैरुद्रैश्छिन्ना, अत्र यगणः मगणः पुनः नगणः सगणः भगणः लघुः गुरुः एवं प्रकारेण अस्य लक्षणं घटते। पुनः अत्र उदाहरणम् अस्ति, प्रसिद्धम् उदाहरणं नीतिशतकस्य। यदा किञ्चिज्ञोऽहं द्विप इव मदान्धः समभवम् तदा सर्वज्ञोऽस्मीत्यभवदवलिप्तं मम मनः। यदा किञ्चित् किञ्चित् बुधजनशकाशादधिगतं तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः इति इदं लक्षणस्य शिखरिणी छन्दसः उदाहरणं वर्तते। अत्र कथं घटते एकं वारम् अत्र अहं दर्शितवान् अस्मि, भवन्तः सम्यक्तया अत्र अवलोकयन्तु। यदा किञ्चि, पश्यन्तु अत्र किमपि नास्ति। यदा किञ्चि चिज्ञोऽहं मगणः द्वीप इव द्वीप इ नगणः पुनः वमदा सगणः पुनः धः सम भगणः लघुगुरुः। तथैव तदा सर्वज्ञोऽस्मीत्यभवदवलिप्तं मम मनः। उदाहरणं सम्यक् घटते अत्र। पश्यन्तु एकं वारं। यदा किञ्चित् किञ्चित् बुधजनसकाशादधिगतं, नाम प्रत्येकं चरणे पृथक् पदानि सन्ति, भिन्न भिन्न पदानि सन्ति, परञ्च लक्षणं तदेव घटते। दृष्टं खलु? तदेव छन्दसः महत्त्वम्, इदमेव छन्दसः वैशिष्ट्यं। प्रत्येकं चरणे पृथक् पृथक् पदानि तत्र संयोजितानि लिखितानि, भावः भिन्नः, अर्थः भिन्नः, अलङ्कारः भिन्नः, रसः भिन्नः, शब्दाः भिन्नाः, वर्णाः भिन्नाः, परञ्च छन्दः तदेव। कियत् कथं वैशिष्ट्यं वर्तते, इदमेव वैशिष्ट्यं खलु। चेत् तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः। कोऽपि गायति इदं पद्यं? नो चेत् अन्यस्मिन् उदाहरणे गच्छामः। गायति कोऽपि? आम् महोदय। गायतु, गायताम्। यदा किञ्चिद्योऽहं द्वीप इव मदान्धः समभवम् तदा सर्वज्ञोऽस्मि अभवत्
मम मनः यदा किञ्चित् किञ्चित् बोधजन सकाशात् अवगतम् तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः। बहु सम्यक्, बहु सुन्दरः स्वरः, सुन्दरः रागः। धन्यवादः महोदय। एवं रेकार्डिंग कृत्वा स्थापयतु यूट्यूब मध्ये। अन्यानि अपि पद्यानि सम्यक्तया गीत्वा संस्थापयतु, तत्र सम्यक् गायति भवान्। अन्यानि छन्दांसि अपि सन्ति, सम्यक् गायतु। प्रथमम् अभ्यासं कृत्वा सम्यक् यथा अस्य पद्यस्य नाम उच्चारणं कृतवान् तथैव अन्यानि अपि शिखरणी छन्दसा बहूनि पद्यानि सन्ति। यथा एवं एकमेकं पद्यं यदि गीत्वा रिकार्ड करोति चेत् बहु भवति। पश्यतु अत्र नाम किमस्ति तद् किं महिम्नस्तोत्रं, शिवमहिम्नस्तोत्रं भगवतः शिवस्य तत्र पुष्पदन्त नाम्ना पुष्पदन्त नामा कविः आसीत्। सः भगवतः शिवस्य कृते किं शिखरणी छन्दसा बहूनि पद्यानि, शिखरणी छन्दसि बहूनि पद्यानि तेन लिखितानि चेत् हरिस्ते सहस्रम्। अहं भिन्न रागे गायामि, पश्यन्तु एकं वारं। हरिस्ते सहस्रम् कमलबलिमाधाय पदयोर् यदेकोने तस्मिन् निजमुदहरन् नेत्रकमलम् गतो भक्त्युद्रेक परिणतिमसो चक्रवपुषा गतो भक्त्युद्रेक परिणतिमसो चक्रवपुषा त्रयाणां रक्षायै त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगताम्। एवं गातुं शक्नुवन्ति। यदा लोके सूक्ष्मं गायति कोऽपि, नो चेत् रागः नास्ति तथापि यदा लोके सूक्ष्मं व्रजति सहसा तद्विपुलताम् यदर्धे विच्छिन्नं भवति कृतसन्धानमिव तत् प्रकृत्या यद्वक्रं तदपि समरेखं नयनयोर् न मे दूरे किंचित क्षणमपि न पार्श्वे रथजवात्। रनिंग फ्लो में यदि पढ़ना है तो इस प्रकार पढ़ सकते हैं। शिव महिम्नः इतोपि सर्वाणि पद्यानि सन्ति। एकं वारं पीडीएफ किं गूगल मध्ये सर्च कुर्वन्ति चेत् प्राप्नुवन्ति, नो चेत् शिवस्तोत्र साहित्यम् एकं पुस्तकं प्राप्तुं शक्नुवन्ति। तत्र बहूनि पद्यानि इतोपि अन्यानि सन्ति, पृथक् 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 छन्दांसि तत्र निबद्धानि वर्तन्ते चेत् एकं वारं शिवस्तोत्रमस्ति, शिवस्तोत्र रत्नावली अस्ति, सामान्य स्तोत्र रत्नावली अस्ति। तद् नाम तानि पुस्तकानि, तानि स्तोत्र रत्नानि अस्माकं पार्श्वे अवश्यमेव भवितव्यानि। तदा एव सम्यक्तया गातुं प्रभवामः खलु। तत्र शिवताण्डव इत्यादिकं, पञ्चरत्न इत्यादिकम्, इतोपि अन्यानि सर्वाणि अपि। यथा तत्र किं छन्दः वर्तते, तत्रापि शिखरणी छन्दः। कां नाम चिताभस्मालेपो दरलमशनं दिक्पटधरो। स्मरन्ति
कुत्रत्यमिदं पद्यं देव्यापराध क्षमापान स्तोत्रम भगवत्याः स्तुतिः अस्ति श्रीमद जगद्गुरु आदिगुरु शंकराचार्येण तदपि लिखितं स्तोत्रम तद स्तोत्रम नाम भवानी कृते बहु प्रसिद्धं स्तोत्रम् अस्ति खलु। प्रथमं पद्यं किम् अस्ति न स्मरामि, कोऽपि स्मरति वा? अस्तु किं महोदय किं गायामि? किं पद्यम्? अन्तिमा। गायतु। यदा लोके सूक्ष्मम्। आम् आम्। गायतु गायतु। यदा लोके सूक्ष्मं व्रजति सहसा तद्विपुलतं यदार्धे विच्छिन्नं भवति कृतो सन्धनं इव तत् उकृत्या वक्रं तदोपि समरेखं नयो नयो न मे दूरे किञ्चित् क्षणमपि न पार्श्वरथो जवत्। सम्यक् अस्ति। इतोपि सम्यक्तया अभ्यासः क्रियते चेत् इतोपि सम्यक्तया गातुं शक्ष्यति खलु। चेत् इतोपि अभ्यासः करणीयः। शिखरणी छन्दसि इतोपि अत्र अहम् इदानीं PDF अन्वेषितवान्, भवतां कृते प्रेषयिष्यामि। शिखरणी छन्दसा महिम्नः अस्तु पद्यम् अस्ति। महिम्नः न मन्त्रं नो यन्त्रं तदपि च न जाने स्तुतिमहो न चाह्वानं ध्यानं तदपि च न जाने स्तुति कथाः न जाने मुद्रास्ते तदपि च न जाने विलपनं परं जाने मातस्त्वदनुशरणं क्लेशहरणम्। अत्र वस्तुतः किं भिन्न भिन्न प्रायः तो किं शिखरणी छन्दांसि सन्ति, परञ्च इतोपि अन्यानि छन्दांसि सन्ति। यथा एकं वारं पठित्वा ज्ञातुं शक्नुवन्ति। यथा नवमं पद्यं वर्तते। नाराधितासि विधिना विविधोपचारैः। किं छन्दः वर्तते अत्र? वसन्ततिलका अस्ति है न। आपत्सुमग्न स्मरणं त्वदीयम्। अत्र किमपि इन्द्रवज्रा वा उपजाति स्यात्। एकं वारं घटयामः, तदा एव सम्यक्तया ज्ञातुं प्रभवामः। जगदम्ब विचित्रमत्र किम्। अत्र किमपि आर्या छन्दः वर्तते। मत्समः पातकी नास्ति। द्वादशतमे पद्ये अनुष्टुप् छन्दः अस्ति है न। एवं प्रकारेण इतोपि अन्यानि पद्यानि नाराधितासि एवं प्रायः एतानि सन्ति। अस्तु चेत् अग्रे गच्छामः। शिखरणी छन्द सन्दर्भे इतोपि कापि जिज्ञासा अस्ति वा? ज्ञातुम् इच्छा जिज्ञासा? नो चेत् इतोपि पृथ्वी छन्दः वर्तते। वाट्सएप मध्ये प्रेषयिष्यामि महोदय। तत् गणव्यवस्थां कृत्वा। प्रेषयन्तु। भवन्तः न प्रेषयन्ति खलु? अहं प्रेषितवान् महोदय। अस्तु सम्यक्। अभ्यासं कृत्वा इतोपि स्वपार्श्वे स्थापयन्तु है न। अभ्यासं यावदाधिक्येन अभ्यासं कुर्वन्ति तावदेव भवतां कृते किं सुकरं भवति। इतोपि पृथ्वी छन्दः वर्तते। जसौ जस यला वसुग्रह यतिश्च पृथ्वी गुरुः। यदि कस्यापि रागः अस्ति चेत् इदमपि
छन्दः सम्यक्तया गातुं प्रभवति। वस्तुतः अत्र मम तु रागः न भवति पृथ्वी छन्दसि। जसौ जसयला वसुग्रहयतिश्च पृथ्वी गुरुः। जसौ जगणः सौ सगणः पुनः जस जगणः सगणः पुनः य यगणः लघुगुरुभ्यां लघुः गुरुश्च न अत्र ल इत्युक्ते लघुः अत्र गुरुः वर्तते चेत् गुरुः चेत् जगण मगण जगण सगण यगण तथा च लघुगुरु। अत्र अस्मिन् छन्दसि वसुभिः अष्टाभिः किमस्ति वसुभिः अष्टाभिः गुहैः नवभिश्च यतिः भवति। नाम यावत्पर्यन्तम् अष्टौ वर्णाः भवन्ति तथा च नववर्णेषु अष्टौ वर्णेषु नववर्णेषु अस्मिन् छन्दसि यतिः भवति। पश्यन्तु जसौ जस यला अत्र पुनः वसुग्रह यतिश्च पृथ्वी गुरुः अत्र नव वर्णाः जसौ जस यला एकं द्वे त्रीणि चत्वारि पञ्च षट् न अष्टाभिः भविष्यति खलु चेत् अत्र पर्यन्तं वसु पर्यन्तं पुनः ग्रहयतिश्च पृथ्वी गुरुः एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव वसु पर्यन्तं यतिः भविष्यति। जसौ जसयला वसु ग्रहयतिश्च पृथ्वी गुरुः एवं गातुं शक्नुवन्ति। अस्य उदाहरणं वर्तते पृथ्वी छन्दसः। दृशौ तव मदालसे वदनमिन्दुमत्यास्पदम् गतिर्जनमनोरमा विजितरम्भ मूरुद्वयम् रतिस्तव कलावती रुचिरचित्रलेखभ्रुवौ अहो विबुधयौवतं वहसि तन्वि पृथ्वी गता। पश्यन्तु अत्र घटितं वर्तते सर्वं सम्यक्तया अस्य अभ्यासं कुर्वन्तु चेत् इतोपि अग्रे भवतां कृते लाभः भविष्यत्येव। पृथ्वी छन्दसि एवमेव इतोपि उदाहरणानि पद्यानि सन्ति। गणव्यवस्था पश्यन्तु एकं वारं कथमस्ति लक्षणे एव कथं घटितमस्ति दृष्टमेव। जसौ जसौ ज सयला सयला मगणः जगण सगण अस्ति खलु ते सोन्त गुरुः अत्र न लिखितं अत्र सगणः पुनः जगणः सोन्त गुरुः अस्ति खलु अत्र सम्यक् अस्ति गणः सम्यक् अस्ति अत्र न लिखितवान् आसम्। पुनः जगणः मध्ये गुरु जगणः पुनः सगणः अंतगुरु सगणः पुनः आदिलघुः कः गणः यगणः पुनः लघुगुरुः। अस्मिन् छन्दसि 17 वर्णाः भवन्ति। शिखरणी छन्दसि कति वर्णाः भवन्ति 17 वर्णाः। शिखरणी छन्दसि अपि तथा च अत्रापि पुनः पञ्चचामरे 16 वर्णाः भवन्ति है न। इतः परं 15 वर्णाः 14 वर्णाः 13 वर्णाः इतोपि पूर्वं भवद्भिः अधीतं 13 12 11 8 एवं प्रकारेण पृथ्वी छन्दसि 17 वर्णाः भवन्ति है न। अष्टाभिः नवभिश्च यतिः भवति। 8 वर्णाः 9 वर्णे 8 वर्णेषु 9 वर्णेषु अस्मिन् छन्दसि यतिः भवति। इतोपि अन्यानि उदाहरणानि सन्ति। प्रसिद्ध श्लोकाः न सन्ति स्तोत्रसाहित्यस्य इमे श्लोकाः न सन्ति श्लोकद्वयमेव। अन्येषु महाकाव्येषु अपि सन्ति पृथ्वी छन्दसः पद्यानि अन्यानि अपि सन्ति। तत्र इतोपि अन्विष्य भवद्भिः अपि लेखनीयानि है न। इदं यथा इदं श्लोकं क्वचित् साहित्ये एव वर्तते है न। अहम् इतः किम् अस्ति केदारभट्टस्य वृत्तरत्नाकरतः इदं पद्यम् अहं लिखितवान्। कचग्रहमनुग्रहं दशनखण्डनं मण्डनं दृगञ्च नमवञ्चनं मुखरसार्
मुखरसार्पणं तर्पणं नखार्दनमतधर्मतर्दनं दृढमपीडनं पीडनं करोति रतिसङ्गरे मकरकेतनः कामिनाम् इति एवं रूपेण भवन्तः अपि गातुं शक्नुवन्ति। अत्र शृङ्गाररसः वर्तते। मकरकेतनः कः वर्तते जानन्ति वा? मकरकेतनः कः अस्ति? मकरकेतनस्य अर्थः कः भवति? मकर राशि केतु राशि न मकरकेतनः अस्ति कामदेवः। ओहो इतोपि तस्य अपरनाम मन्मथः अस्ति तस्य एव अहं कथयामि खलु। शृङ्गाररसः वर्तते खलु अत्र। रतिसङ्गरे विलासगृहं, रतिसङ्गरे मतलब विलासगृहं, जायागृहं वा उत किं वेश्यागृहं कामिनां नाम विलासिनां करोति कः न पीडयति दृढम पीडनम् एवं अस्ति। नखार्दन मतर्दनं नखच्छेदादिकं तत्र शृङ्गाररसे एव संभोग शृङ्गारे भवति। शृङ्गारस्य अपि भेदद्वयं भवति। इतोपि समयः मिलति चेत् अन्यदपि किमपि पठामः। अस्तु इदानीम् अत्र तु छन्दसन्दर्भे वयं पठन्तः स्मः, रससन्दर्भे नास्ति। परञ्च अत्र प्रायः प्रत्येकं यानि अपि उदाहरणानि सन्ति तत्र अलङ्काराः सन्ति, छन्दांसि सन्ति, इतोपि रसाः सन्ति सर्वत्र, है न? चेत् सर्वम् अध्येतव्यं। बहु इतोपि नाम अधीतुं बहु किमपि वर्तते। अस्तु चेत् कोऽपि गायति वा पृथ्वी छन्दसन्दर्भे? नो चेत् अत्रैव अद्य विरमामः। 16 पुनः 17 18 19 20 श्वः पठित्वा संस्थापयामः, है न? महोदयः 73 कोड् मध्ये ये छन्दाः सन्ति तानि केवलं विलिख्य प्रायः एतानि एव छन्दांसि सन्ति, है न? छन्दस् शब्दः वस्तुतः सकारान्तः वर्तते। एकं वारं चिन्तयन्तु। छन्दस् शब्दः सकारान्तः वर्तते। अस्य रूपं छन्दः छन्दसि छन्दांसि, छन्दः छन्दसि छन्दांसि, छन्दसा छन्दोभ्यां छन्दोभिः एवं रूपं चलति, है न? अतएव अजन्त नाम रामः रामौ रामाः, छन्दः छन्दौ छन्दाः एवं रूपं न चालयितव्यम्। एवं रूपाणि अस्य न भविष्यति, है न? छन्दः छन्दसि छन्दांसि, वृत्तं वृत्ते वृत्तानि, छन्दः छन्दसि छन्दांसि सकारान्तः, मनः सदृशः मनस् अस्ति खलु। मनस्शब्दः मनः मनो मनांसि, यशः यशसि यशांसि, इतोपि अन्यानि अपि सन्ति। बहूनि पदानि सन्ति। बहवः तादृशाः सकारान्ताः शब्दाः सन्ति येषां रूपाणि नाम एवमेव चलन्ति प्रायः। महोदय छन्दः पुंलिङ्ग वा नपुंसकलिङ्गे अस्ति खलु। तदेव तु अहं सूचयन्नासम् इदानीं यावत्। छन्दःशब्दः सकारान्त सकारान्त नपुंसकलिङ्गे अस्ति। सकारान्तः नपुंसकलिङ्गे सकारान्तः वस्तुतः सकारान्तः। यशस् तेजस् तेजसपि, तेजः तेजसि तेजांसि, मनः मनसि मनांसि, है न? यशः यशसि यशांसि, है न? इतोपि छन्दः छन्दसि छन्दांसि। अत्रैव उदाहरणमपि अस्ति, है न? हरिणी छन्दः अपि तथैव भवति। रसयुग हयैंसौ भ्रौ स्लौ गो यदा हरिणी तदा। अत्रापि 17 वर्णाः भवन्ति। नगण सगण मगण रगण सगणैः गुरु लघुगुरुभ्यां च हरिणी नामकं वृत्तं भवति। 6 4 सप्तषु 3 स्थानेषु अत्र यतिः भवति, है न? अत्र पश्यन्तु। नगणः सगणः मगणः रगणः सगणः पुनः लघु गुरुः रसयुग हयैंसौ भ्रौ स्लौ गो यदा हरिणी। कुत्र कुत्र विश्रान्तिः? षडक्षरेषु 4 अक्षरेषु
सप्त अक्षरेषु सप्त वर्णेषु है ना एतावान् नाम यतिः भवति। यदा उदाहरणं पश्यन्ति तदा ज्ञास्यन्ति। न समररसनाः है ना अत्र षड्वर्णाः कालं भोगाश्चत्वारः जलं धनयौवनम् अत्र अन्तिमं यावत् है ना चेत् एवं प्रकारेण कुरुत सुकृतं यावन्नेयं तनुः प्रविशीर्यते किमपि कलना कालस्येयं प्रधावति सत्वरा तरुणहरिणी संत्रस्तेव प्लव प्रविसारिणी। एवं प्रकारेण अस्य नाम उदाहरणं वर्तते। इतोपि हरिणी छन्दसा अन्यानि उदाहरणानि अन्यानि अपि अन्येषु महाकाव्येषु भवद्भिः है ना अन्वेष्टव्यानि। विपुलहृदयैरन्यः विपुलहृदयैरन्यैः कैश्चित् जनितं जगज्जनितं पुरा एवं प्रकारेण गातुं शक्नुवन्ति है ना। हरिणी छन्दः चेत् हरिणी छन्दः वर्तते अत्र पुनः पृथ्वी छन्दः। अत्र सामान्यमस्ति बहु रागः नास्ति परञ्च ये नाम गायन्ति ते गातुं शक्नुवन्ति। इतः परं वर्तते मन्दाक्रान्ता चेत् मन्दाक्रान्ता सन्दर्भे वयं पुनः श्वः पठामः एकं वारं है ना। मन्दाक्रान्ता छन्द सन्दर्भे श्वः पठामः। आम् महोदय। हाँ अस्तु इतोपि किमपि प्रष्टुकामाः सन्ति किमपि सूचयितुम् इच्छन्ति ज्ञापयितुम् इच्छन्ति चेत् इतोपि सूचयितुं शक्नुवन्ति। शुभरात्रि महोदय। हाँ हाँ अस्तु अस्तु चेत् गच्छामि। श्वः मिलामः। आं महोदय धन्यवादः। नमो नमः। नमो नमः।